यज्ञमय जन्त देवाः तानि धर्माणि प्रथमा यज्ञेन यज्ञमय जन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं मयमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्य सम्भूत पृथिव्यैरथाच्च विश्वकर्मण समवर्ततादीं सत्यत्वष्टाविदरूपमेति सत्पुरुषस्य विश्वमाजानमग्रे वेदाहवेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतैः भवति नान्यः पन्था विद्यते जनाय घोरधरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः जन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं मयमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्य सम्भूत पृथिव्यैरथाः विश्वात्मानं